श्री गणेशाय नमः। सर्वेभ्यः नवरात्रपर्वणः शुभाशयाः। नवरात्रं प्रचलति, आरब्धम्। अद्य प्रथमदिनमस्ति। दुर्गा पूजा इत्यादिकं प्रचलति प्रायः। अतः बहुजनाः सर्वे आगच्छन्ति वा न वा अहं न जानामि, तथापि वयम् आरम्भं कुर्मः। एकवारं सर्वे श्लोकाः, तन्नाम 14 श्लोकाः अपि समापिताः, पठिताः, दृष्टाः विस्तरेण। पुनः एकवारम् इदानीं पुनस्मरणार्थम् अहम् उपस्थिता अस्मि। किञ्चित् वेगेन, यतः अहं चिन्तयामि यत् अत्यन्तसरलश्लोकाः पठितमेव पुनः पुनः पठने कदाचित् जामिता भवेत्, बोर् भवेत्। अतः तदेव वक्तव्यं, सः एव विषयः। तथापि कर्तव्यबुद्ध्या किञ्चित् अहं तत्र पुनस्मरणं पुनः स्मरणं कारयितुम् इच्छामि। यतः प्रायः मासत्रयं जातं स्यात्। जून् अन्तिमसप्ताहे एतद् आरब्धमस्ति। जुलै, आगस्ट्, सेप्टेम्बर् समाप्तम्, अतः मासत्रयं समाप्तं। प्रथममासे पठितं कदाचित् विस्मृतं स्यात् अस्माभिः। एकवारं स्मरामः, परीक्षा तु अग्रे स्यात्। अतः परीक्षादृष्ट्या न पठन्तु, केवलं ज्ञानदृष्ट्या पठति चेत् परीक्षा अपि भवति, ज्ञानमपि भवति। अतः केवलं परीक्षा एव कान्सन्ट्रेट् करणम् इति मास्तु। ज्ञानमस्ति चेत् सहजतया सर्वेषां प्रश्नानाम् उत्तरं वक्तुं वयं शक्नुमः। अतः तथा पठनम् उत्तमः क्रमः। इदानीं प्रथमकक्षातः यावता विस्तरेण गतं तथा अहं न गच्छामि। यतः 14 श्लोकानां पुनः तथैव गच्छामः चेत् पुनः मासत्रयं भवति। तथा तु न क्रियते। केनचित् उक्तम्, अत्र अरुणकुमारवान्य केनचित् उक्तम् एवं 20 श्लोकाः इति। 20 श्लोकाः चेदपि एकस्यां कक्षायां पुनस्मरणे 6 कक्ष्याः अपेक्षिताः भवन्ति। अहं तु यावत् शक्यं कक्षा चतुष्टये, चतस्रुषु कक्षासु सामान्यतः समापयितुम् इच्छामि। पश्यामः, तत्र अकस्मात् अवशिष्टं चेत् नयामः अग्रे। यतः तत्र पुनः पुनः तथैव कथने अर्थः नास्ति, पठितमेव। अपि च एतदेव पुनः तत्र वेब्सैट् मध्येपि भवति, भवन्तः तत्रापि द्रष्टुं शक्नुवन्ति। उक्तमेव चर्वितचर्वणं भवति। अतः किञ्चित् किञ्चित् किं महता वेगेन एव तत् चित् करणीयमिति अहं किञ्चित् पुनस्मरणं कर्तुम् इच्छामि। सर्वथा न क्रियते इति नास्ति, किन्तु तावत् एवं 6 कक्षासु यथा 20 श्लोकाः इत्युक्ते पश्यामः अद्य कति श्लोकाः भवन्ति इति एकस्यां कक्षायां, तदनुसारम् अग्रिमकक्षासु चिन्तयामः। अपि च अद्यैव न्यूनाः दृश्यन्ते। एवं नवरात्रम् इत्यतः कदाचित् आगामी सप्ताहेपि न्यूनं भवितुम् अर्हन्ति, अथवा आगामी सप्ताहे विरामः वा किम् इति चिन्तयामः। किमपि न चिन्तितं। यदि कुत्रापि ग्रामान्तरं गम्यते चेत् सर्वैः विराममपि दातुं शक्नुमः। अस्तु, इदानीम् अहम् एकवारं पठित्वा तस्य केवलम् अर्थम्, एतत्तु नीतिचन्द्रिका अस्ति। चित्तूरु बोर्ड् परीक्षां कदाचित् केचन स्वीकृतवन्तः स्युः। एवम् अर्थदृष्ट्या एव अत्र प्राधान्येन अहम् इदानीं वदामि। सामान्यतः व्याकरणदृष्ट्या इत्युक्ते अधिकं न उच्यते। अत्र पर्यायपदं, समानार्थकपदम् अथवा विरुद्धपदम् अथवा एवं परीक्षासु एकः प्रश्नः दीयते, तत्र 4 उत्तराणि आगच्छन्ति। अत्यन्त सरलप्रश्नाः एव भवन्ति। सामान्यतः एवं एकरीत्या अहं वदन्ती गच्छामि। अस्तु, प्रथमः श्लोकः। अजरामरवत् प्राज्ञो विद्यामर्थं च साधयेत्, गृहीत इव केशेषु मृत्युनाधर्ममाचरेत् इति। अत्र अजरः अमरः इव इत्युक्ते मम वार्धक्यं नास्ति, मम मरणं नास्ति इतिवत् अत्र तथैव लिखितमस्ति। अजरः जरारहितः, अमरः मृत्युरहितः। एवं तद्वत् प्राज्ञः नाम पण्डितः, प्रकर्षेण जानाति इति प्राज्ञः। स पण्डितः विद्याम् अर्थं नाम धनं च सम्पादयेत्, साधयेत्। एवम् अपि च मृत्युना केशेषु गृहीतः इव धर्मम् आचरेत्। मृत्युः अद्यैव आगत्य सः अस्माकं केशं, शिखां गृहीत्वा स्थितवान् इव, नाम मृत्युः सन्निहितः अस्ति इति मत्वा
धर्मसङ्ग्रहः करणीयः, धर्माचरणं पुण्यकार्यं कर्तव्यं। नाम मृत्युः नयति चेत् अनन्तरं किमपि पुण्यकार्यं कर्तुं न शक्नुमः। अतः इदानीं मृत्युः सन्निहितः इव, नाम शीघ्रं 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 पुण्यकार्यम् अत्यधिकं सम्पादनीयं। कस्मिंश्चित् क्षणे वा मृत्युः आपतेत् इति मत्वा धर्मकार्याणि कर्तव्यानि। तदेव अस्माकं बैंक बैलेंस इति यद् वदामः, पुण्यं पापं न ज्ञायते कियत् कृतम् अस्माभिः इति। अतः पुण्यस्य बैलेंस अधिकं तत्र भवेत्। तद्वत् पापं चेत् पुनः क्षीणता एव, बैंक बैलेंस नास्ति वा तथा एवं विचिन्त्य उत्तमकार्याणि कुर्याम। कुर्याम इत्युक्ते वयं कुर्याम इति अस्माभिः कर्तव्यं। जनः एवं कुर्यात् इति अहम् एवं गच्छामि अग्रे अधिकम् उक्त्वा। तस्य भावार्थः एवमेव अस्ति। अतः पुनः मया न उच्यते यमेन यमालयं प्रति मम नयनाय अधुना एव केशेषु अहं गृहीतः अस्मि। मृत्युः यमः आगत्य पार्श्वे एव स्थितवान्, कस्मिंश्चित् कलेपि मां नयेत् इति मत्वा प्रतिक्षणं, तन्नाम भीत्या भवितव्यमिति नार्थ, अयो यमः आगतवान् मम मरणं भविष्यति इति एवं न तात्पर्यं। पुण्यकार्यं कर्तव्यम् इति धिया इति उद्देश्येन एवम् उक्तम्। अनन्तरं समयावकाशः न भविष्यति अस्मिन् जन्मनि इति विचिन्त्य पुण्यकार्याणि कर्तव्यानि इति प्रथम श्लोकस्य अर्थः। द्वितीयः श्लोकः, अत्यन्तकोपः कटुका च वाणी दरिद्रता च स्वजनेषु वैरं नीचप्रसङ्गः कुलहीनसेवा चिह्नानि देहे नरकस्थितानाम्। एतद् ये नरके सन्ति तेषां देहे एतादृश चिह्नानि लक्षणानि। यथा इदानीं कश्चन रोगः भवति चेत् वैद्यः अस्मान् पृच्छति, टैफाइड् वा अन्य कोऽपि ज्वरः वा वैरल् वा डेङ्ग्यू वा मलेरिया वा, एवं तस्य रोगस्य कानिचन चिह्नानि भवन्ति। एवमेव नरकस्थितानां स्वर्गे स्थितानां च देहे कानिचन चिह्नानि भवन्ति, तानि एतानि इति। गतपक्षे प्रायः कक्षात्रयतः पूर्वमिति चिन्तयामि, स्वर्गस्थितानां त्रिदिवस्थितानां देहे चिह्नानि इति एकः श्लोकः अस्माभिः पठितः आसीत्। भवन्तः स्मरेयुः। शततमम् अथवा एकाधिक-एकशततमः श्लोकः स्मरेयुः भवन्तः। सदा प्रसन्नं मुखमिष्टवाणी सुशीलता च स्वजनेषु सख्यं सतां प्रसङ्गः कुलहीनहानिः चिह्नानि देहे त्रिदिवस्थितानाम् इति तथा श्लोकः आसीत्। त्रिदिवस्थितानां नाम स्वर्गे स्थितानाम् इति तत्र आसीत्। आरम्भे एव वयं नरकस्थितानां चिह्नानि वयं पठितवन्तः। द्वितीयः श्लोकः आसीत्। इदानीं नाम श्लोकद्वयम् अस्ति अत्र, तद् भवन्तः स्मरेयुः इति तत् स्मारितवती। अस्तु। अत्यन्तकोपः कटुकावाणी, कटु रूक्षं रूढ् इति वयं वदामः। दरिद्रता नाम दारिद्र्यं, स्वजनेषु स्व आत्मजनेषु प्रियजनेषु एव द्वेषः वैरं, नीचप्रसङ्गः, दुर्जनानां सहवासः, यः कुलहीनः अस्ति तस्य सेवा, एतत् सर्वमपि नरकस्थितानाम् इत्युक्ते नरके स्थिताः एतादृशकार्याणि कुर्वन्ति अथवा एतादृश स्वभाववन्तः भवन्ति। अत्र यानि लक्षणानि उक्तानि। अतः वयं कुत्र स्मः इति अस्माभिः स्वयं मौल्यमापनं कर्तव्यं। नीचप्रसङ्ग इत्यत्र कठिनपदार्थ इत्यादिकं सर्वं मया अत्र न पठ्यते। एवं नरकस्थितानां चिह्नानि, कदाचित् इदानीं नरकस्थितस्य चिह्नं किमपि 4 उत्तराणि भवन्ति। तत्र नीचप्रसङ्गः वा दरिद्रता वा एवं किमपि दत्त्वा पुनः अन्य 3 उत्तराणि एवं भवितुम् अर्हन्ति परीक्षासु इति। एतादृश प्रश्नाः भवितुम् अर्हन्ति इति भवतां निमित्तं वदन्ती अस्मि। अत्र तदेव अधिकः क्रोधः, रूक्षं वचनम् अथवा अपभाषणं, नाम यद् न वक्तव्यं। भाषणम् इत्युक्ते तत्र स्टेज् गत्वा स्पीच् एव भाषणं न, सम्भाषणं कथनम् इत्यर्थः। भाषणम् इत्युक्ते भाषव्यक्तायां वाचि, अतः तथा अर्थः। दारिद्र्यं, स्वस्य एव जनेषु द्वेषभावः, दुर्जनानां सहवासः, नीचकुलोत्पन्नस्य सेवा। इदानीम् आधुनिककाले सर्वत्र नीचकुलोत्पन्नानामपि सेवा कर्तव्यानि भवति कार्यधिया। अस्तु, सः अन्यः विषयः। किन्तु अत्र श्लोके
एतानि लक्षणानि केषां भवन्ति इत्युक्ते ये नरके सन्ति तन्नाम इदानीं भूलोके स्मः चेदपि एतादृशकार्यं यदि क्रियते तदपि वन् टैप् आफ् एकप्रकारकः नरकः इति वयं चिन्तयितुं शक्नुमः। नरकवासमेव अनुभवन्ति एतादृशाः स्वभावाः येषां सन्ति ते नरकवासम् एव अनुभवन्ति इत्यर्थः। अतः नरकं गत्वा तत्र किं भवति वा वयं न जानीमः इति एवञ्च अस्य अर्थः। तृतीयः श्लोकः अनभ्यासेन वेदानाम् आचारस्य च वर्जनात् आलस्यादन्नदोषाच्च मृत्युर्विप्रां जिघांसति। मया कदाचित् उक्तमासीत् कक्ष्यायाम् एवं 14,100 श्लोकाः ये सन्ति प्रतिदिनम् एकवारं पठ्यते चेत् अस्माकं कण्ठस्थं भवति। ते श्लोकाः कण्ठस्थाः भवन्ति इति अहं न जानामि कति जनाः कृतवन्तः इति। यथा विष्णुसहस्रनाम पठामः, ललितासहस्रनाम पठामः, प्रतिदिनं दैवकार्यं किञ्चित् किमपि कुर्मः, तथा यदि पठ्येत, यदि पठनं स्यात् तर्हि एतावता कण्ठपाठः कण्ठस्थम् अभविष्यत्। केचन कृतवन्तः स्युः, न कृतवन्तः स्युः। यतः मासत्रयम् अतीतं, दिने एकवारं पठति चेदपि नाम कुत्रचित् कदाचित् किमपि स्मरणं कुर्मः तर्हि सः श्लोकः स्मृतिपथम् आयाति। एवं कण्ठस्थं कुर्मः चेत् वरं वयं चिन्तयामः कदाचित् ज्येष्ठाः स्मः कथं कण्ठस्थं भवति, एवं किमपि नास्ति। अतः प्रतिदिनं बै हार्ट् इति न करणीयम्, एकवारमेव पठनीयं। गच्छता कालेन स्वयं कण्ठस्थं भवति तद्। अपि च अनभ्यासेन वेदानाम् अनभ्यासेन वेदानाम् अभ्यासः न क्रियते चेत् आचारस्य शिष्टाचारस्य उत्तम स्वभावस्य वर्जनात् त्यागात् आलस्यात् अन्नदोषाच्च मृत्युः जिघांसति। मृत्युः विप्रान् विप्रान् इत्युक्ते ब्राह्मणान् जिघांसति इति अत्र मारयिष्यति इति। अपवित्रम् आहारम् इति अस्ति। अन्नदोषम् इत्युक्ते एतत् कदाचित् उक्तमासीत् मया। अपवित्रम् आहारम् इत्युक्ते अशुद्धमपि स्यात् अथवा पर्युषितम् इति यद्वदामः, यातयामं पर्युषितम् इति आयुर्वेदे उच्यते। पूर्वमपि मया उक्तमासीत् अस्य श्लोकस्य विवरणसमये। इदानीं तु वयं अधिकं कुर्मः पाकम्, अधिकं तिष्ठति, पुनः शीतके फ्रिड्ज् मध्ये स्थापयन्ति, पुनः ओवन् मध्ये तस्य उष्णीकरणं कुर्वन्ति, तद् पर्युषितं भवति इति। अस्माकं दृष्ट्या नष्टं न भवति इति वयं सेवामहे, किन्तु आयुर्वेददृष्ट्या घण्टात्रयं जातं चेत् सः आहारः पुनः न सेवनीयः इति। कालः इदानीं भिन्नः अस्ति, सर्वे सेवन्ते, खादन्ति। एवञ्च अन्नदोषः इत्युक्ते तत्र तथा भवितुम् अर्हति। एवं पर्युषितं नाम यत् नष्टः आहारः अस्ति अपवित्रमपि भवितुम् अर्हति। तस्य विवक्षा कथयितुः विवक्षा कथमस्ति इति एवमपि अर्थं वक्तुं शक्नुमः। चतुर्थः श्लोकः अनभ्यासे विषं विद्या अजीर्णे भोजनं विषं विषं गोष्ठी दरिद्रस्य भोजनान्ते जलं विषम्। यदि अभ्यासः न क्रियते तर्हि विद्या एव विषं भवति। भोजने अजीर्णम् अस्ति चेदपि भोजनं क्रियते चेत् विषं भवति। अतः कदाचित् लङ्घनं परमौषधम् इति एका उक्तिः अस्ति। विषं गोष्ठी दरिद्रस्य, निर्धनः यः अस्ति तस्य आदौ धनं वा भोजनं वा आवश्यकं। तमुद्दिश्य सभां कुर्मः चेत्, गोष्ठी किमपि स्पीच् भाषणं कुर्मः चेत् तद् तस्य न रोचते, तस्य इष्टाय न भवति। विषमिति अर्थे। विषमित्युक्ते साक्षात् पाय्सन् दद्मः इति एवं न अर्थः। भोजनान्ते जलं विषम् आयुर्वेद प्रकारे स्यात् तद् विषं भवति इति अस्य अर्थः। एकवारं भावार्थमपि पठामः। अभ्यासस्य अकरणेन, करणं विना विद्या नष्टा भवति। यथा इदानीं किञ्चन शास्त्रम् अधीतं भवति, शास्त्रस्य अध्यापनं कुर्मः चेदेव शास्त्रस्थाः विषयाः, तन्नाम ग्रन्थस्थाः विषयाः ये अधीता आसन् ते विषयाः कदा अस्माकं स्पष्टतां यच्छन्ति इत्युक्ते यदा वयम् अध्यापयामः, छात्रान् अध्यापयामः, तदा पुनः पुनः स्वाध्यायः क्रियते, विमर्शनं कुर्मः, कुत्र कुत्र किमस्ति इति अन्वेषणं कुर्मः। तथा क्रियते चेदेव तत्र पुनः
वयं तत्र इदमित्थम् इति किञ्चित् तादृशस्थितिं प्राप्तुं शक्नुमः, अन्यथा सा विद्या नष्टा भवति। अत एव कश्चन श्लोकः अस्ति, आचार्यात् पादमादत्ते पादं शिष्यस्वमेधया पादं सब्रह्मचारिभ्यः पादं कालक्रमेण च। न जानामि पूर्वतन सुभाषित कोर्स् मध्ये तद् आसीत् वा इति स्मरणं नास्ति, प्रायः न स्यात् इति चिन्तयामि। बहवः जानीयुः, अत्यन्तसुन्दरः श्लोकः। वयं चिन्तयामः इदानीं सः इंजिनियर् अस्ति, बी पठितम् अथवा अन्यत् किमपि ग्रन्थं पठितवान् इति, तर्हि ग्रन्थस्थाः सर्वे विषयाः तस्य अत्र सन्ति वा इत्युक्ते नैव। तर्हि सः न पठितवान् वा, पठितवान्, सः अधीतवान्, अधीत्य परीक्षा अपि लिखिता, उत्तमाङ्काः प्राप्ताः, डिस्टिङ्क्षन् प्राप्तं स्यात्, तथापि कदा सः तत्र निष्णातः भवति इत्युक्ते तद् पुनः ते विषयाः अन्यं प्रति अध्यापनीयाः, तत्र पुनः चिन्तनमन्थनं कर्तव्यम्। अत एव श्लोके उक्तम् अस्ति, आचार्यः यावन्तं विषयं पाठयति तत्र आचार्यात् पादमादत्ते शिष्यः पादम् इत्युक्ते 1/4 इति वदामः, 1/4 इति वक्तव्यं, क्वार्टर् इति वदामः चेत् अन्यथा अर्थः भवति, अन्यथा चिन्तयन्ति क्वार्टर् इत्युक्ते। अतः 1/4 नाम चतुर्षु एकभागमेव गृह्णाति शिष्यः। आचार्यात् पादमादत्ते, पादः इत्युक्ते तथा, पादं शिष्यः स्वमेधया स्वबुद्धिशक्त्या सः पुनः पादभागं, पुनः 1/4 चतुर्षु एकभागं सम्पादयति। पादं सब्रह्मचारिभ्यः, सब्रह्मचारिणः इत्युक्ते क्लास्मेट्स्, सहपाठिनः, तैः सह चिन्तनामन्थनादिकं कृत्वा पठित्वा पुनः किञ्चित् ज्ञानं प्राप्नोति। पादं कालक्रमेण च पुनः स्वाध्यायं कुर्वन् अध्यापयन् अनुभवं सम्पादयन् सः अवशिष्ट भागस्य भागरूपं ज्ञानं प्राप्नोति इति तस्य श्लोकस्य तात्पर्यम्। अतः इदानीं चिन्तयन्तु, भवन्तः एव न भवन्तः जानन्ति सर्वेपि, मात्र एतादृशश्लोकानाम् अत्यन्तसरलाः श्लोकाः, अत्र बहवः ज्ञानिनः सन्ति, एतादृश कक्षां चालयितुमपि समर्थाः सन्ति, एवमेव आगच्छन्ति ते कक्षाम्। अस्तु, नाम केचन नूतनतया अपि पठन्तः सन्ति। एतादृशश्लोकमेव यदि वयं भवन्तः यदि अन्यत्र पाठयन्ति तर्हि वयं पाठयितुं शक्नुमः, कुत्रचित् किञ्चित् पाठ्यतां, तदा पाठनेन अध्यापनेन अस्माकं ज्ञानं वर्धते। वयम् इदानीं शृणुमः, त्यजामः, यदा पाठयामः कश्चन प्रश्नः आगच्छति, पुनः चिन्तनं कुर्मः, कोशं पश्यामः, विभक्तिवचनादिकं पश्यामः, ज्ञानं वर्धते। अतः कृपया किञ्चित् यद् ज्ञातं पाठनार्थम् अथवा कथञ्चित् तस्य ज्ञानस्य उपयोगाय कुत्रचित् व्यापारः भवतु, व्यापारः इत्युक्ते वाणिज्यं न, क्रिया इत्यर्थः, भवतु इति मम निवेदनं। संस्कृतं केनचित् प्रकारेण पाठ्यतां, तदेकम् उत्तम सेवा एव। यथा ललिता सहस्रनाम्नि भाषारूपा बृहत्सेना इति, भाषारूपा अस्ति एषा वाणी, अतः अस्याः सेवा अपि देवी सेवा एव अस्माकं। पञ्चमः श्लोकः, अनारोग्यम् अनायुष्यम् अस्वर्ग्यं चाति भोजनम् अपुण्यं लोकविद्विष्टं तस्मात् तत्परिवर्जयेत्। अहं किञ्चित् वेगेन गच्छामि। अनारोग्यम् अनायुष्यम् एतत् सर्वम् अत्र आरोग्यरहितत्वम्, आयुष्यं नास्ति चेत् अस्वर्ग्यं नाम नारकं नाम नरकस्य भावः, तन्नाम नरकम्, अतिभोजनं पुण्यराहित्यं तन्नाम पापं, लोकद्वेषः, एतत् सर्वमपि त्यक्तव्यम्, एतद् कोऽपि न इच्छति। अतः अत्र भावार्थमेव आधिक्येन पठन्तु भवन्तः, भवतां समीपे अस्ति, तत्र अपलोड् कृतमस्ति, एतत् सर्वमपि अस्ति एव। अतिभोजनम् अनारोग्यं जनयति, आयुषः क्षीणत्वं प्रापयति, एतत् सर्वं पापजनकम्। अतः लोकाः तन्नाम जनाः द्विषन्ति, द्वेषं कुर्वन्ति, द्विषन्ति, तस्मात् तत् त्यक्तव्यम् इति अग्रिमश्लोकः। अनित्यानि शरीराणि विभवो नैव शाश्वतः नित्यं सन्निहितो मृत्युः कर्तव्यो धर्मसङ्ग्रहः। प्रथमश्लोके आसीत् अजरामरवत् प्राज्ञो विद्यामर्थं च साधयेत् गृहीत इव केशेषु मृत्युना धर्ममाचरेत् इति आसीत्। मृत्युना धर्ममाचरेत् स एव विषयः अत्र
षष्ठश्लोके उत्तरार्धे स एव प्रकारान्तरेण अस्ति। नित्यं सन्निहितो मृत्युः कर्तव्यो धर्मसङ्ग्रहः। एतत् श्रवणात् तत् स्मर्यते। अतः पश्यन्तु कियत् सरलं, तमेव विषयम् एवमेव प्रकारान्तरेण वदति। अतः शरीराणि अनित्यानि, शरीराणि इति बहुवचनम् अस्ति। शाश्वतं न अस्माकं शरीरम्, अधिकाधिकं 100 वर्षाणि जीवेत्, तथैव विभवः ऐश्वर्यमपि न शाश्वतं, तथापि वयं तदर्थम् ऐश्वर्यनिमित्तं शरीरनिमित्तं वयमेव ग्रेट् इति आत्मानं मन्यामहे। सर्वमानवस्य स्वभावः सः। यः तथा न मन्यते सः साक्षात् भगवान् एव। नित्यं सन्निहितो मृत्युः, मृत्युः समीपे एव अस्ति इव मत्वा धर्मसङ्ग्रहः, धर्मसञ्चयः तद् कर्तव्यम्। वयं किं कुर्मः? धनस्य सङ्ग्रहं कुर्मः। अत्र धर्मसङ्ग्रहः कर्तव्यः इति लिखितः अस्ति। धर्मसङ्ग्रहः अग्रिम जन्मनि उपयोगाय भवति। धर्मसङ्ग्रहः, धनसङ्ग्रहः तु अस्माकं पुत्राः पौत्राः अनुभवन्ति, वयं तेषां निमित्तं सङ्गृह्य स्थापयामः। एवं यदा कदापि मृत्युः सम्भवेत् तस्मात् पुण्यकार्याणि कर्तव्यानि इति तस्य श्लोकस्य अर्थः। सप्तमम्, अनेक संशयोच्छेदी परोक्षार्थस्य दर्शनं सर्वस्य लोचनं शास्त्रं यस्य नास्त्यन्ध एव सः। यस्य लोचनं नामकं लोचनमेव शास्त्रं यद् नास्ति शास्त्रं सः वस्तुतः अन्धः, ब्लैण्ड् इति वदामः खलु। यस्य नेत्रं नाम द्रष्टुं न शक्नोति सः अन्धः। वस्तुतः कः अन्धः इत्युक्ते एतादृश एव यद्यपि किञ्चन सुभाषितम् आगतमासीत्, यस्य गुणाः अनन्तरमपि तिष्ठन्ति मरणानन्तरमपि सः वस्तुतः जीवति इति। तथैव वस्तुतः जीवनं नाम तत्। अत्र अन्धत्वं नाम तस्य नेत्रं सम्यक् एव स्यात्, सः द्रष्टुं शक्नोति, किन्तु अत्र यस्य शास्त्रज्ञानं नास्ति सः अन्धः। सर्वस्य लोचनं शास्त्रम्। अतः शास्त्रं किं करोति? अनेकेषां संशयानां नाशं करोति। अस्माकं ये सन्देहाः डौट्स् सन्ति तस्य उच्छेदि, नपुंसकलिङ्गम् अस्ति, उच्छेदि इति शास्त्रं नपुंसकलिङ्गस्य एकवचनं। परोक्षार्थस्य दर्शनं, ये प्रत्यक्ष अर्थाः न ज्ञायन्ते तत् परोक्षरूपेण सर्वम् अस्मान् ज्ञापयति, बोधयति, कारयति, अवगमयति। तादृशं शास्त्रं यस्य नास्ति सः वस्तुतः अन्धः, द्रष्टुं न शक्नोति इति। अतः शास्त्रं येन न अधीतं सः अन्धः एव। अत्र अस्ति बहूनां संशयानां निवारकम् अज्ञातविषयाणाम् अवगमनं नाम ज्ञानं कारकं। सर्वस्य नेत्रं शास्त्रं यदस्ति तद् येन न अधीतं, यः न अधीतवान् सः अन्धः। अन्धः इव किमपि द्रष्टुं न शक्नोति इत्युक्ते अवगन्तुं ज्ञातुं न शक्नोति इति तात्पर्यम्। अन्नदाता भयत्राता विद्यादाता तथैव च जनिता चोपनेता च पञ्चैते पितरः स्मृताः। अत्र पञ्च जनाः सन्ति, अन्नदाता भयत्राता विद्यादाता जनिता चोपनेता, सर्वमपि ऋकारान्तपुल्लिङ्गः। एतत् सर्वं मया श्लोकस्य विवरणसमये उक्तमस्ति, अतः इदानीं तद् पुनरपि न उच्यते। पुनरुक्तिः दोषाय साहित्ये, यथा अस्माकं पुनस्मरणं तु समीचीनं, पुनस्मरणं कर्तव्यं, पुनरध्ययनं कर्तव्यं, पुनः विमर्शः कर्तव्यः, स्वाध्यायः कर्तव्यः, किन्तु पुनरुक्तिः श्लोके लेखने पुनरुक्तिः दोषाय। यथा वयं काम्पौण्ड् गोडे कन्नडे जानन्ति, एवं क्याच् इति उक्त्वा पुनः तस्य ग्रहणम् इति एकपदं प्रयोगं कुर्मः। एतत् सर्वमपि द्विरुक्तिः, पुनरुक्तिः दोषाय साहित्ये। अतः एकवचने एकपदेन एक अर्थः उक्तः चेत् पुनः तत्र न प्रयोक्तव्यम् इति। एवं पञ्च पितरः सन्ति, अन्नदाता भयत्राता विद्यादाता जनिता चोपनेता। अर्थः ज्ञातः। यः अन्नं ददाति भयात् रक्षति, विद्यां ददाति जनयिता, उपनयन संस्कारं च निर्वर्तयति इत्येते पञ्चपितरः। पञ्चमातरः अपि कदाचित् आगतं न स्मरामि, आगतमासीत् इति
स्मरणं मम अस्तु। नवमः श्लोकः अस्ति। अपमानं पुरस्कृत्य मानं कृत्वा तु पृष्ठतः स्वकार्यमुद्धरेत् प्राज्ञः कार्यध्वंसो हि मूर्खता। बहुधा अस्माकं मूर्खता भवितुम् अर्हति। कथमित्युक्ते मूर्खता इति कार्यध्वंसः। कदाचित् अपमानम् अभवत्, किन्तु ओ मम एवम् अपमानम् अभवत् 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 इति चिन्तयन्तः वयं तत्रैव भ्रमणं कुर्वन्तः कार्यम् अस्ति करणीयं समापनीयं न कुर्मः। तद् अपमाननम् अभवत् इत्येव चिन्तयित्वा तत्रैव रौण्ड् कुर्वन्तः भ्रमणं कुर्वन्तः तद्विषये शिरोवेदनाम् अनुभवन्तः भवामः। तदा कार्यध्वंसः भवति, कार्यनाशः भवति। अतः बुद्धिमान् किं कुर्यात्, प्राज्ञः पण्डितः यः जानाति धीमान् सः किं कुर्यात् इत्युक्ते मानं पृष्ठतः कृत्वास्तु तस्मिन् समये किमपि जातं तद् पार्श्वे स्थापयित्वा संस्थाप्य स्वस्य कार्यं साधयेत्, स्वकार्यम् उद्धरेत् प्राज्ञः। यदि न करोति सः प्राज्ञः न इत्येव। अतः एवमेव गतं न चिन्तयेत् प्राज्ञः इति अपि एका उक्तिः अस्ति। गतं गतं नाम यद् जातं जातं, पास्ट् इस् पास्ट् गतं। परन्तु सामान्यतः अस्माकं बहूनां मनुष्याणां मानवानां एवम् अभवत् एवम् अभवत् एवम् अभवत् एवं न भवितव्यम् आसीत् इति चिन्तयन्तः तत्रैव चिन्तां कुर्वन्तः भवामः। अतः तत्त्वोपदेशः सरलः, आचरणं कष्टाय। एवं गतं न चिन्तयेत् प्राज्ञः। यदि गतम् एव चिन्तयन् भवति स प्राज्ञः न भवति, प्राज्ञत्वं नश्यति। अतः प्राज्ञत्वं रक्षणीयं चेत् गतं न चिन्तनीयम् इति। एवं च अत्र प्राज्ञः स्वस्य कार्यं साधयेत्। अपमानं जातं चेदपि तत् पार्श्वे संस्थाप्य तस्मिन् क्षणे यद् करणीयं तत् करणीयं। वयं महतां जीवन गाथां शृणुमः। गाथा इत्युक्ते कथा, जीवनचरितं बहूनां। ते तथैव आचरितवन्तः, तथैव जीवनं यापितवन्तः। अपमानं जातं चेदपि यद् कार्यं साधनीयं तत् साधितवन्तः। तेषामपि कष्टानि भवन्ति स्म। अग्रिमश्लोकः। अभिवादनशीलस्य नित्यं वृद्धोपसेविनः चत्वारि तस्य वर्धन्ते आयुर्विद्या यशोबलम्। अभिवादनं यः करोति, प्रतिदिनं यः ज्येष्ठानां वृद्धानां सेवां करोति तस्य चत्वारि वर्धन्ते। कानि चत्वारि? आयुः, विद्या, यशः, बलम् इति सरलमस्ति। अग्रे गच्छामः। किन्तु पूर्वतनश्लोके इदानीम् अभिवादनशीलः नित्यं वृद्धोऽपि सेविनः, समयः एव न भवति ज्येष्ठानां सेवां कर्तुं वा नमस्कारं कर्तुमपि बहूनाम्। इदानीं जीवनशैली एव भिन्ना। वयं पश्यामः, जनरलैस् न करणीयं सर्वत्र इति न, केचन एवं भवन्ति। अस्तु। अर्थातुराणां न गुरुर्न बन्धुः, कामातुराणां न भयं न लज्जा, विद्यातुराणां न सुखं न निद्रा, क्षुधातुराणां न रुचिर्न वेला। ये अर्थातुराः सन्ति, अर्थातुराः ये सन्ति तेषाम्, अर्थातुराणाम् इति षष्ठीबहुवचनम्। अर्थः इत्युक्ते धनं। धनसम्पादने एव ये मग्नाः सन्ति तेषां गुरुभावः वा बन्धुः ज्येष्ठः इति किमपि कापि भावना तेषां न भवति। बिसिनेस् मैण्ड् इति वदामः खलु, वाणिज्यबुद्धिः। एक पैसापि तस्य नष्टं न भवेत्, सः केवलं वाणिज्यमेव चिन्तयति। अतः गुरुः अपि न, बन्धुत्वमपि नास्ति, गुरुत्वमपि नास्ति। एवमेव कामातुराणां भयमपि न, लज्जापि न। विद्यातुराणां न सुखं न निद्रा, विद्यार्जने एव ते आसक्ताः। ते अतः निद्रामपि परित्यज्य सुखमपि परित्यज्य विद्यासङ्ग्रहे उद्युक्ताः भवन्ति, लीनाः भवन्ति। क्षुधातुराः, क्षुत् इत्युक्ते बुभुक्षा, तेषां समयः अपि न, रुचिः अपि न। रुचिं यदि पश्यन्ति, इदानीं तु बुभुक्षा अस्ति, यत्किमपि लभ्यते चेत् खादनीयम्। अतः तेषां स्थितिः एवमस्ति। आतुरः इत्युक्ते रोगी। सर्वत्र आतुरशब्दः अस्ति। आतुरालयः इत्यपि अत्र कठिनपदार्थे अस्ति, वैद्यालयः इति। अस्तु, अग्रे गच्छामः। अहिंसा सत्यमस्तेयं शौचमिन्द्रियनिग्रहः एवं सामाजिकं धर्मं चातुर्वर्णे ब्रवीत् मनुः। अत्र एतदेव पश्यामः। सामाजिकः धर्मः नाम कः? धर्मः नाम कर्तव्यं। तत्र
मनुः एवम् उक्तवान् सर्वैः करणीयं सर्वेपि कुर्युः न एकोऽपि तत्र अपवादबोधः सर्वैः करणीयं किं वदतु अहिंसा हिंसा न कर्तव्या सत्यवाक्यपरिपालनं चौर्यस्य अकरणं शुचित्वपालनम् इन्द्रियनिग्रहः एतत् सर्वं सर्वैः कर्तव्यम् इति अग्रे गच्छामः आचारः परमो धर्मः श्रुत्युक्तस्मार्थ एव च तस्मादस्मिन् सदा युक्तो नित्यं स्यादात्मवान् द्विजः आचारः इत्युक्ते अत्र उत्तमः आचारः सदाचारः इत्येव अर्थः वेदेषु उक्तः स्मार्तः आचारः एव श्रेष्ठः धर्मः स्मार्तः इत्युक्ते अत्र स्मृति सम्बद्धः इत्यर्थः स्मार्तः इत्युक्ते स्मार्था माध्वा इति एवं न अर्थः स्मृतिषु इति इत्येव अतः आत्मवान् आत्मवान् इति मया पूर्वमपि उक्तं यः सर्वेषामपि आत्मा भवति एव निर्विकारचित्तः इत्युक्ते कुत्रापि मोहः नास्ति तादृशः ब्राह्मणः सर्वदा आचारयुक्तः स्यात् अतः आत्मवान् ब्राह्मणः सर्वदा आचारयुक्तः स्यात् इति एवम् अर्थः बहु वेदान्तदृष्ट्या न गन्तव्यं सामान्य अर्थः स्वीकरणीयः अत्र पूर्वं पञ्चपितरः स्मृताः इति आगतमासीत् तत्र मातरः स्मृताः इति अस्ति आदौ माता गुरो पत्नी ब्राह्मणी राजपत्निका धेनुर्धात्री तथा पृथ्वी सप्तैता मातरः स्मृताः स्वमाता गुरोः पत्नी ब्राह्मणी राजपत्निका धेनुः धात्री पृथ्वी नाम भूमिः एताः सप्त मातरः अतएव वयं मातरं मत्वा एव एतद् प्रातः उत्थाय वयं क्षमां पादस्पर्शं क्षमस्व मे इति भूमातरं वयं वदामः अग्रे आपद चतुर्दश पंचदश आपदां कथितः पन्था इन्द्रियाणामसंयमः तज्जयः सम्पदां मार्गो येनेष्टं तेन गम्यताम् सम्पदां मार्गः अपि अस्ति आपदां मार्गः आपदाम् इत्युक्ते कष्टानां सम्पदाम् इत्युक्ते सम्पत् भरित युक्त मार्गः मार्गद्वयमस्ति अस्माकं पन्था अत्र प्रथमपादे पन्थाः इति पदप्रयोगः अस्ति द्वितीयपादे मार्गः इति समानः अर्थः पन्थाः पन्थानौ पन्थानः पथिन् शब्दः नकारान्तः पुल्लिङ्गः एवं मार्गः इति तु सरलः आपदां पन्थाः कथितः अत एव कथितः इति अस्ति पन्थाः इति पुल्लिङ्ग एकवचनं किं तच्च इन्द्रियाणाम् असंयमः तद् इन्द्रियाणाम् असंयमः निग्रहः नास्ति चेत् आपदः भविष्यन्ति तर्हि सम्पदः कथं भविष्यन्ति इत्युक्ते तज्जयः इन्द्रियाणां जयः पञ्चेन्द्रियाणि यानि सन्ति वयं जानीमः तस्य तद् जेतव्यम् अस्माभिः वयम् इन्द्रियाणां दासाः वयं न भवेम अस्माकं कंट्रोल् मध्ये नियन्त्रणे भवेयुः तानि इन्द्रियाणि तदा सम्पदः मार्गः भवति अतः एवं मार्गद्वयमस्ति येन इष्टं तेन गम्यताम् यः मार्गः इष्यते तेन मार्गेण गच्छतु भवान् इति एवं मार्गद्वयं दर्शितमस्ति भवान् आपदिच्छति वा सम्पदिच्छति वा इति यदिच्छति तदनुगुणं व्यवहरतु स एव अर्थः अत्र अस्ति अतः यः मार्गः इष्यते सः मार्गः अनुस्रियताम् तस्य मार्गस्य अनुसरणं करोतु सर्वोऽपि मानवः आपदां मार्गं कः इच्छति आपदां मार्गं न इच्छति किन्तु इन्द्रियाणां संयमः अपि कष्टाय एवं क्लेशः आप्तद्वेषात् भवेन् मृत्युः परद्वेषात् धनक्षयः राजद्वेषात् भवेन् नाशो ब्रह्मदेशात् कुलक्षयः सर्वत्र द्वेषद्वेष इति अत्र लिखितमस्ति आप्तानाम् इत्युक्ते स्वजनानां क्षयः हानिः परः इत्युक्ते अन्यः बहुषु सन्दर्भेषु उक्तमस्ति मया सन्दर्भानुसारम् अवगन्तव्यं परः इत्युक्ते अन्यः अर्थः भवति श्रेष्ठमिति अर्थः भवति शत्रुः इति अर्थः भवति एवम् अत्र स्वजनैः सह कलहेन द्वेषेण वा मृत्युः भविष्यति इतरेषां द्वेषकरणेन धनहानिः जायते कथं जायते इति वयं
अस्माकम् अनुभवबलात् सर्वे जानन्ति राज्ञा सह यदि द्वेषः क्रियते नाशः भवति तस्य ब्रह्मणा सह द्वेषेण कुलहानि तस्य वंशस्य हानिः भवति। सप्तदशः उदारस्य तृणं मित्तं शूरस्य मरणं तृणं विरक्तस्य तृणं भार्या निःस्पृहस्य तृणम् इत्यत्र मया उक्तमासीत् तृणम् इति जातम् अत्र तृणम् इति तत्र ऋणं नास्ति इति उक्तमासीत्। निःस्पृहस्य तृणं जगत् अत्र भार्या जानन्ति पत्नी इति वित्तं धनम् एवमस्ति। यस्य जनस्य धनविषये विरक्तिः अस्ति विरक्तिः नाम व्यामोहः नास्ति अटैच्मेंट धनसंग्रहविषये तस्य दृष्ट्या धनं तृणसमानम्। रणाङ्गणे यः शूरः अस्ति तस्य दृष्ट्या मरणं तृणसमानम्। यदि मरणं सः मरणात् भीतः भवति चेत् सः सैनिकः एव न भवति योधः न भवति न गच्छति युद्धार्थम्। अतः तस्य दृष्ट्या तद् तृणं रणरङ्गे वा मरणं भवति तस्य वीरमरणम् इति वदन्ति। कुटुम्बजीवने यस्य आसक्तिः एव नास्ति सांसारिक जीवने संसार इत्यस्य वस्तुतः प्रपञ्च इत्यर्थः अतः कुटुम्ब परिवार इत्येव पदप्रयोगः उचितः। कुटुम्बजीवने यस्य आसक्तिः न विद्यते तस्य दृष्ट्या पत्नी तृणसमाना भवति। अतः सः विरक्तः अस्ति कुत्रापि तस्य आसक्तिः नास्ति अनासक्तस्य जगत्तेव तृणसमानं भवति सः विरागी वैराग्यं प्राप्नोति। अष्टादशः श्लोकः उद्योगिनं पुरुषसिंहमुपैति लक्ष्मीः दैवेन देयमिति का पुरुषा वदन्ति। दैवं निहत्य देवम् अथवा दैवम् उभयतापि कुरु पौरुषमात्मशक्त्या यत्ने कृते यदि न सिद्ध्यति कोऽत्र दोषः। अत्र केचन विनोदेन वदन्ति अहं प्रयत्नं कृतवान् यत्ने कृते यत्नः कृतः यदि न सिद्धं तर्हि किं करोमि कः दोषः अत्र एवं न भिन्नरीत्या तस्य निरूपणं करणीयं तस्य अर्थः निरूपणीयः। यत्ने कृतेपि यदि न सिद्धम् उक्तमासीत् मया पूर्वम् आदौ श्लोकविवरणसमये यदि न सिद्धं फलं न प्राप्तं तर्हि मया कृतः यत्नः एव सम्यक् नास्ति प्रयत्नः मया कृते यत्ने कः दोषः अस्ति अत्र इत्युक्ते अत्र कः दोषः इतोपि समीचीनतया मया कथं करणीयमासीत् इति तत्र विमर्शः करणीयः इति तत्र तात्पर्यम्। उद्योगिनम् उद्योगः इत्युक्ते प्रयत्नशीलम् इत्यर्थः न तु जाब् नौकरी इति एतदपि उक्तमासीत्। लक्ष्मीः तस्य समीपे स्वयमेव आगच्छति अत एव पुरुषसिंहः इति पदप्रयोगः कृतः। केवलं पुरुषः न सः पुरुषसिंहः यः सदा प्रयत्नं करोति सः पुरुषसिंहः। परन्तु का पुरुषाः सामान्याः नीचाः दुष्टाः किं वदन्ति देवः ददातु गवर्नमेंट ददातु भाग्यलक्ष्मी गृहलक्ष्मी साक्षात् धनं प्रतिमासं मम अकौंट मध्ये आगच्छतु किमर्थं मया कष्टेन उद्योगं कृत्वा सम्पादनीयं नाम सर्वकारः ददातु मुख्यमन्त्री वा प्रधानमन्त्री इदानीं देवः इत्युक्ते अस्माकं कृते देशे एतेव देवाः खलु ते यच्छन्तु अहं सुखेन तिष्ठामि इति। अतः ते किं वदन्ति दैवेन देयम् इति वदन्ति सः ददातु मह्यम् इति वदन्ति किन्तु तथा न देवं निहत्य आत्मशक्त्या पौरुषं कुरु स्वस्य शक्ति प्रदर्शनं करोतु स्वस्य सामर्थ्यं दर्शयतु स्वस्य सामर्थ्येन सम्पादयतु किम् उपविश्य किमपि कार्यं विना अन्यः ददातु इति चिन्तयति तथा कृते अपि यदि न सिद्ध्यति आत्मशक्त्या कार्यं कृतं चेदपि प्रयत्ने कृते अपि यदि फलं न सिद्धं तर्हि कः अत्र दोषः मया कृते यत्ने इति चिन्तनीयः विचारणीयः अंशः इति तत्र उपकारपरो धर्मः परार्थं कर्म नैपुणं पात्रे दानं परः कामः परो मोक्षो वितृष्णता। अत्र वयं वितृष्णा इत्युक्ते तृष्णाराहित्यम् आशाराहित्यम् आशा न भवेत् तत्र तथा अर्थः पर अपश्यन्तु अत्र परः इत्यस्य श्रेष्ठः इति अर्थः अस्ति। उपकारः श्रेष्ठः धर्मः तदर्थमेव पूर्वमपि कदाचित् विवरणे उक्तं परोपकारः पुण्याय पापाय परपीडनम् इति। अतः उपकारः क्रियते चेत्
एतद् उपकारविषयेपि प्रायः अहं स्मरामि। कथावल्लर्यां काचित् कथा आसीत् तत्र काशी विषये, काशी विश्वनाथ मन्दिरसमीपे तत्र दम्पत्योः काचित् कथा आगच्छति, उपकारविषये अस्ति तत्र। भवन्तः स्मरन्ति इति चिन्तयामि। अतः उपकारः अत्यन्तं श्रेष्ठः धर्मः। केनापि रूपेण उपकारः क्रियतां, सत्पात्रे दानं क्रियतां, यत्किमपि क्रियताम्, उपकारः कर्तुं न शक्यः चेत् अपकारस्तु नैव कर्तव्यः। अतः क्रियासु नैपुण्यं श्रेष्ठं प्रयोजनं भवति, निपुणता। तत्पात्रे दानं श्रेष्ठः धर्मः। वयं कदाचित् सर्वे अहं दानं कृतवान् इति सर्वे जानीयुः, तस्य फोटो स्वीकृत्य स्टेटस् मध्ये स्थापनं। अतः कदाचित् अस्माकं प्रादेशिकभाषायां काचित् आभाणकम् उक्तिः भवति, दक्षिणहस्तेन दत्तं वामहस्तेन न ज्ञातव्यं। तन्नाम कुत्रापि न वक्तव्यम् अस्माभिः, तस्य पुण्यफलं न प्राप्यते इति। एवम् अतः सत्पात्रे दानं करणीयं। निर्धनः अस्ति, यस्य आवश्यकता अस्ति, निर्धनबालकाः भवन्ति, अध्ययने असमर्थाः भवन्ति धनं विना, तादृशेभ्यः साहाय्यं क्रियते चेत् सा पुण्यकार्यं, धर्मः। एवम् अत्याशाराहित्यं श्रेष्ठः मोक्षः भवति इति अत्र लिखितमस्ति। 20तमः। एकेन शुष्कवृक्षेण दह्यमानेन वह्निना दह्यते हि वनं सर्वं कुपुत्रेण कुलं यथा। एवमेव सुपुत्रेण इत्यस्य कश्चन श्लोकः भवति। अत्र कुपुत्रस्य पूर्वमुक्तमस्ति। अतः यथा एकः शुष्कवृक्षः वह्निना दह्यमानः समग्रं वनं दहति, अग्निना भस्मसात् करोति, तथा कुपुत्रः नाम दुष्टः पुत्रः, कुपुत्रः, कु इति योजयति चेत् तत्र दुष्टः इति भवति। यथा शङ्कराचार्यस्य अस्मिन् स्तोत्रे अस्ति, कुपुत्रो जायेत क्वचिदपि कुमाता न भवति। तत्र कु इत्यस्य दुष्टः इति एवम् अर्थः। कुत्सितः पुत्रः कुपुत्रः। एवं दुष्टः पुत्रः समग्रं कुलं नाशयति। यथा शुष्ककाष्ठः, वह्निना दह्यमानः शुष्ककाष्ठः न केवलं सः वृक्षः, समग्रवनमेव तत्र दग्धं भवति, तद्वत् अस्य कुलं दग्धं भवति इति तत्र तात्पर्यम्। अतः एतादृश श्लोकेषु अहं तु एकम् उदाहरणम् उक्तवती, तथा अर्थदृष्ट्यापि भवन्ति, लघु लघु व्याकरणदृष्ट्यापि भवन्ति प्रश्नाः। एवमेव इति वक्तुं न शक्यते। पूर्वतन पाठेषु कथावल्लरी स्यात्, सुभाषितम् अथवा अन्यान्यपाठाः स्युः व्योम, तत्र यथा मल्टिपल् चाय्स् उत्तराणि भवन्ति तद्वदेव तथैव दीयते, सरलमेव भवति। अतः ज्ञानदृष्ट्या एव अध्ययनं भवतु। सुपुत्रेण अत्र पूर्वतनश्लोके कुपुत्रेण अस्ति, अस्मिन् श्लोके कुपुत्रेण सुपुत्रेण इति अस्ति। उत्तमः पुत्रः। एकेनापि सुवृक्षेण पुष्पितेन सुगन्धिना वासितं तद्वनं सर्वं सुपुत्रेण कुलं यथा। अतः पुष्पितेन सुगन्धिना, एकेन पुष्पितेन यथा सुवृक्षेण समग्रं वनं वासितं सुगन्धयुक्तं कृतं, तथैव सुपुत्रेण, अतः सर्वे सुपुत्राः भवेम इति तत्र तात्पर्यम्। कोकिलानां स्वरो रूपं नारीरूपं पतिव्रतं, विद्यारूपं कुरूपाणां क्षमारूपं तपस्विनाम्। अत्र क्षमारूपं तपस्विनाम् इति अस्ति। अतः क्षमां तु तपस्विनः किं मानवाः अपि कर्तुं शक्नुवन्ति। कुत्रचित् कश्चन दोषः भवति, तत्र क्षमा, किन्तु क्षमा इत्यस्य एवमपि अर्थः अस्ति। वयं सम्भाषणे वदामः, कृपया क्षमां करोतु, क्षम्यताम्, तस्य क्षमत्वं नास्ति इति वदामः। कुत्रचित् सामर्थ्यम् इत्यर्थे अपि भवति। अपि च सहन, पेशन्स् इति भवति, तत्रापि अर्थः भवति। अत्र पश्यन्तु अत्र। अतः एतावन्तः अर्थाः मया उक्ताः। कोकिलः सुन्दरं कूजति, तस्मात् वयं कोकिलः सुन्दरः इति भावयामः।
तन्नाम कोकिलस्य श्रेष्ठः गुणः तस्य स्वरः। पातिव्रत्यमेव नार्याः रूपम्। दर्शनेन सुन्दराः न चेदपि यदि ते विद्यावन्तः तर्हि ते रूपवन्तः। तपस्विनां सहनागुणः एव श्रेष्ठं रूपं भवति। अत्र सहनागुणः नाम क्षमा इत्यस्य। ततः पूर्वमस्ति विद्यारूपं कुरूपाणाम्। एतदपि मया स्मारितं तत्र कथावल्यार्यां तदा कश्चन स्मृतवान् अपि। अष्टावक्रस्य कथायां वयं श्रुतवन्तः, स्मरामः च। अतः तेषां रूपं किं तर्हि विद्या एव इति। अग्रे कोतिभारः समर्थानां किं दूरं व्यवसायिनां को विदेशः स विद्यानां कप्परप्रियवादिनाम्। अत्र विद्याविषये मया तदा तदा विच्यते विद्वान् सर्वत्र पूज्यते। इदानीं गतपक्षे गतसप्ताहेपि आसीत् विद्वान् सर्वत्र पूज्यते, विद्वत्त्वं च नृपत्वं च इति। एवं विद्या अत्र कः विदेशः? सविद्यानां कः विदेशः? विद्यासहितः यः अस्ति, विद्यासहिताः ये सन्ति, विद्या सविद्यानाम् इति बहुवचनम्। अतः विदेशः का? सर्वोऽपि स्वदेशः एव। सर्वत्र सः जयं स्वस्य कार्यं साधयितुं शक्नोति। अतः समर्थानां, ये समर्थाः सन्ति तस्य अतिभारः इति किम् अस्ति? व्यवसायिनां, ये परिश्रमं कुर्वन्ति तेषां दूरम् इति किम् अस्ति? सविद्यानां विदेशः इति कः अस्ति? प्रियवादिनां कः परः? परः नाम अत्र शत्रुः इत्यर्थः। प्रियं ये वदन्ति तेषां शत्रुः। यदि अप्रियं वदामः तर्हि झटिति शत्रूणां समूहः एव भविष्यति। अतः प्रियवादिनां परः नाम शत्रुः कोऽपि न भवति। कोऽर्थपुत्रेण जातेन यो न विद्वान् न भक्तिमान् काणेन चक्षुषा किं वा चक्षुपीडैव केवलम्। एतत् मया उक्तमासीत् काणेन चक्षुषा इति। काणः नाम तत्र व्याकरणे भवति अक्ष्णाकाणः इति। एकेन नेत्रेण अन्धः भवति चेत् सः अक्ष्णा, एकवचनमस्ति। अक्षि अक्षिणी अक्षीणी अक्षिपदस्य तत्र अक्ष्णाकाणः इति भवति। नाम एकेन नेत्रेण सः द्रष्टुं न शक्नोति, तस्यैव काणः इति उच्यते। अतः काणेन चक्षुषा किं किं प्रयोजनं? तेन द्रष्टुं न शक्यते खलु। तेन वृथा चक्षुपीडा एव भवति। कदाचित् चक्षु वेदना भवति वा अन्यत् किमपि भवति, पीडा एव, अन्यत् किमपि न सिद्ध्यति। तत्र किमस्ति? कोऽर्थः यः पुत्रः विद्यायुक्तः भक्तियुक्तः वा न भवति। कोऽर्थपुत्रेण जातेन यो न विद्वान् न भक्तिमान्। न विद्वान् न भक्तिमान्, तस्मिन् विद्या अपि नास्ति, भक्तिः अपि नास्ति ज्येष्ठानां विषये। तादृशात् पुत्रात् किं प्रयोजनम् इति। यथा अत्र नेत्रविषये अस्ति। दृष्टिशक्तिहीनं नेत्रं किमपि प्रयोजनं न साधयति, नेत्रपीडा एव भवति इति अस्य तात्पर्यम्। चक्षुः इति नपुंसकलिङ्गम्। कक्कालः कानि मित्राणि को देशः कौ व्ययागमौ कस्याहं का च मे शक्तिः इति चिन्त्यं मुहुर्मुहुः इत्युक्ते पुनः पुनः कार्यसाधनाय कः कालः, समयः योग्यः इति वारं वारं चिन्तनं कर्तव्यम्। यतः एतत् सर्वकार्ये विषयेपि अन्तर्भवति। विशिष्य कृषिकाः सम्यक् जानन्ति। वृष्टिकाले एव ते धान्यसस्यस्य आरोपणं कुर्वन्ति। किं ग्रीष्मकाले कुर्वन्ति? समयं दृष्ट्वा खलु करणीयं। तथैव कः कालः योग्यः इति चिन्तनीयम्। एतद् विषये तदर्थं स्मर्यते। एते बिजिनेस् वाणिज्यजनाः केचन शेर् बिजिनेस् कुर्वन्ति। अतः ते जानन्ति शेर् कदा कुत्र इन्वेस्ट् करणीयं, कियत् धनम् इन्वेस्ट् करणीयम्। अतः तदा ते तद्विषये बहु निपुणाः भवन्ति। अतः एवं बहुषु विषयेषु यत्र कुत्रापि वयम् एतद् अन्वयं कर्तुं शक्नुमः। कार्यसाधनाय तत् पर्टिक्युलर् यद् निर्दिष्टं कार्यमस्ति तस्य साधनाय कः कालः समीचीनः इति वारं वारं चिन्तनं कर्तव्यं। वास्तविकतया मित्राणि कानि इति आलोचनीयं। समुचितं स्थानं किम् इत्यपि आलोचनीयं। व्ययः कः आगमः च इति
मन्तव्यं कार्यसम्पादनाय मम कियती शक्तिः अस्ति इति विचारणीयम् एते विषयाः पुनः पुनः विमृष्टव्याः नाम सर्वेषु विषयेषु कश्चन कुत्रचित् एकस्मिन् प्रदेशे नगरे इति चिन्त्यताम् एकं भूमिं क्रेतुम् इच्छति सोऽपि चिन्तयति उत्तम एरिया अस्ति वा प्रदेशः सम्यक् अस्ति वा सर्वं सुष्ठु लभ्यते वा अथवा कीदृशः जनाः वसन्ति तत्र किं सुरापानिनः तत्र सहजतया किञ्चित् एवं चिन्तयन्ति अथवा तत्र कुत्रचित् जलसमस्या अस्ति वा एवं सर्वप्रकारेण चिन्तनं भवति अतः सर्वेषु कार्येषु अपि एतद् एषः विषयः अन्वितः भवति मित्रविषये स्यात् कालः देशः व्ययः आगमः अस्तु मम समीपे कियत् धनम् अस्ति अहं किं कर्तुं शक्नोमि इति कस्याहं कस्य सम्बद्धः इति एवं पुनः पुनः चिन्तनीयम् इति शक्तिरिति चिन्त्यं मुहुर्मुहुः अहं किं सम्बद्ध इत्युक्ते अहं कुतः आगतः वेदान्तविषयः अस्ति कस्याहम् इति पूर्वं कदाचित् मया उक्तमिति स्मरामि अस्तु क्वचित् दृष्टः क्वचित् तुष्टो रुष्टस्तुष्टक्षणे क्षणे अव्यवस्थितचित्तस्य प्रसादोऽपि भयङ्करः कश्चन अस्ति सः कदाचित् कुपितः भवति क्वचित् रुष्टः कदाचित् नाम एकस्मिन् काले रुष्टः अत्यन्तं कुपितः भवति कदाचित् सन्तुष्टः भवति कदाचित् कुपितः कदाचित् सन्तुष्टः प्रतिक्षणं तस्य मानसिक रीतिः परिवर्तते अतः तं दृष्ट्वा भीतिः भवति यतः तस्य चित्तमेव अव्यवस्थितं व्यवस्थितं नास्ति सम्यक् नास्ति तस्य मनः अतः अव्यवस्थितचित्तस्य प्रसादः अपि भयङ्करः अतः इदानीं तादृशजनान् कदाचित् किं वदन्ति एतेषां मानसिकरोगः अस्ति तेषां कृते किमपि औषधं देयम् इति कदाचित् यदि तस्य आधिक्यं भवति कदाचित् तथा चिन्तनं भवितुम् अर्हति एवम् अव्यवस्थितचित्तस्य प्रसादः अपि अनुग्रहः अपि प्रसन्नता अपि भयङ्करः भीतिं जनयति कारणं सः पुनः कस्मिन् क्षणे कुपितः भवति इति न ज्ञायते अतः एवं तस्य सः प्रसन्नः अस्ति चेदपि सन्तुष्टः अस्ति चेदपि अस्माभिः जागरूकैः भाव्यं भीतिः भवति इत्यस्य अर्थः अग्रे अस्ति गुणैरुत्तमतां याति नोच्चैरासन संस्थितः प्रासादशिखरस्थोऽपि काक किं गरुडायते अतः उन्नतनम् इत्युक्ते हैट् इति न अर्थः तत्र तस्य गौरवं स्थानम् इति यथा महाराजः सिंहासने उपविशति अतः सामान्यः कश्चन काकः वा गर्दभः वा सिंहासने उपविशति चेत् किं सः महाराजः भवति नैव खलु अतः कैः भवति गुणैः उत्तमतां याति अतः उच्चैः आसनसंस्थितः उत्तमतां न याति उन्नत आसने उपविष्टः चेत् सः उत्तमः इति न भवति अतः उदाहरणं दत्तं प्रासादशिखरस्थः एकः महाप्रासादमस्ति बङ्ग्ले इति अस्ति राजप्रासादः तस्य शिखरे उपविष्टः काकः किं गरुडः भवति वा गरुडायते इति उक्तमासीत् गरुडः इव आचरति इति एतद् एवम् अतः काकः एव गरुडः एव तदर्थं कश्चन श्लोकः अपि मया श्रावितः आसीत् कृष्णः अपि कृष्णः को वेदप्पि काकयोः वसन्तकाले सम्प्राप्ते काकः इति तत्र तु तस्य ध्वनिविषये आसीत् पिकः सुन्दरं कूजति इति गरुडायते इति अग्रे संस्थितः याति इत्युक्ते वस्तुतः गच्छति इति उत्तमतां याति इत्युक्ते अत्र प्राप्नोति इत्यर्थः अस्मिन् श्लोके याति या प्रापणयति अस्ति या प्रापणयत्येव धात्वर्थः याति इत्युक्ते गच्छति प्राप्नोति एवम् अर्थः सन्ति या इति याति यातः यान्ति अग्रे चलन्ति तारा रविचन्द्रमण्डलं चलेच्च मेरुर्विचलेच्च मन्दरः कदापि काले पृथिवी चलेच्च वै चलेन्न धर्मः सुजनस्य वाचिकम् एतादृश सुजनस्य तन्नाम सज्जनस्य वचनं कदापि अन्यथा न भवति इति अस्य तात्पर्यम्
अन्यत् किमपि किमपि अन्यथा भवितुम् अर्हति, किन्तु सज्जनानां वचनम् अन्यथा न भवति इति वयं पुराणेषु बहुधा शृणुमः। कश्चन यतिः ऋषिः भवति, तेषां शापाः भवन्ति, सर्वदापि तत्र पुराणादिषु वयं पठामः, शापः वरम्, एतद्वयं सर्वदा भवत्येव। वरं भवति, अन्य कोऽपि शापः भवति। एवं बहुधा कथाः श्रूयन्ते। तथा सुजनस्य वाचिकं तेषां शाप ते न प्रतिस्वीकर्तुं शक्नुवन्ति। अनन्तरं किं वदन्ति? शापपरिहारं वदन्ति। एवं च सुजनस्य, तन्नाम सज्जनस्य वचनं कदापि अन्यथा न भवति, न चलेत्। एकवारं विततं न भवति, असत्यं न भवति इति तात्पर्यं। चन्द्रमण्डलमपि चलेत्, ताराः अपि नक्षत्राणि अपि चलेयुः, मेरुः अपि चलेत्, मन्दरः अपि चलेत्, पृथिवी अपि चलेत्, किन्तु धर्मः अपि चलेत्। सुजनस्य वाचिकं नाम सज्जनस्य वचनस्य महत्त्वम् अत्र निरूपितमस्ति अस्मिन् श्लोके, अस्मिन् सुभाषिते। अतः एतद् न चलति, सुजनस्य वाचिकं न चलति, स्थिरः एव तिष्ठति। सत्पुरुषस्य धर्मस्य च माहात्म्यं वर्णितम् अत्र अस्ति। चलेच् वै चलेन्न धर्मः सुजनस्य वाचिकं, धर्मः न चलति, सुजनस्य वाचिकं च न चलति। ताराणां भूषणं चन्द्रो, नारीणां भूषणं पतिः, पृथिव्या भूषणं राजा, विद्या सर्वस्य भूषणं। पुनरपि अत्र विद्यायाः सर्वमपि अस्ति, बहवः विषयाः सन्ति, तथापि अन्तिमपादस्य, श्लोकस्य अन्तिमपादस्य पुनः विद्या सर्वस्य भूषणं। भूषणं नाम अलङ्कारः। इदानीं सद्यः अपि कश्चन श्लोकः एतादृशः एव आगतः आसीत्। विद्या सर्वत्र पूज्यते, विद्या सर्वस्य भूषणम्। अन्यत्र सर्वत्र सीमितता भवति। ताराणां भूषणं चन्द्रः, नारीणां स्त्रीणां, ताराणां भूषणं नक्षत्राणां भूषणं चन्द्रः, नारीणां भूषणं पतिः, पृथिव्याः भूषणं राजा। यदि राजा नास्ति तर्हि अराजकता भवति। तत्र कश्चन राजा भवेत्, सः सम्यक् शासनं कुर्यात्, प्रजाः सुरक्षिताः तिष्ठेयुः, प्रजानां योगक्षेमं सम्यक् सः पश्येत्, तेन द्रष्टव्यम्। एवं तदा एव तद् शोभते, पृथिवी तदा एव शोभते। अतः पृथिव्याः भूषणं राजा, विद्या सर्वस्य भूषणं। किन्तु यस्य विद्या अस्ति सः, तस्य तदेव भूषणम् इति। अत्र भूषणं नाम अलङ्कारः। विद्यायाः महत्त्वमेव अत्र सूचितम्। सर्वेषाम् अलङ्कारप्राया भवति विद्या, विद्याविहीनः पशुः। 30तमः त्यज दुर्जन संसर्गं भज साधु समागमं, कुरु पुण्यमहोरात्रं स्मर नित्यमनित्यताम्। अत्रापि इदानीं सामान्यतः भवन्तः किञ्चित् एकवारं मननं कुर्वन्तु। तत्र गृहीत इव केशेषु मृत्युनाधन्ममाचरेत् इति एकत्र आगतम्। अनन्तरम् एकस्मिन् श्लोके शरीराणि अनित्यानि इत्यत्र पुनः तत्र धर्मसङ्ग्रहः, मृत्यु नित्यं सन्नीतो मृत्युः कर्तव्यो धर्मसङ्ग्रहः इति एकत्र आसीत्। अत्रापि तत्सदृशमेव, कुरु पुण्यमहोरात्रं स्मर नित्यमनित्यताम्। अत्र सः एव अर्थः, भिन्न श्लोकः तावदेव, पूर्वार्धं भिन्नम् अस्ति। त्यज दुर्जन संसर्गं भज साधु समागमं, दुर्जनानां सहवासं त्यज, सज्जनानां सहवासं भज नाम करोतु। साधु समागमम् इत्युक्ते अहोरात्रं पुण्यं कुरु, दिवा डे अण्ड् नैट् इति वदामः, सर्वदा निरन्तरं पुण्यकार्याणि करोतु, कुरु, त्वं कुरु इत्यर्थः। अनित्यतां नित्यं स्मर, अस्माकम् अनित्यत्वं, वयं न शाश्वताः, अतः अनित्यत्वम् अस्ति। वयं नित्यम् इत्युक्ते शाश्वतम्, अनित्यम् इत्युक्ते अशाश्वतम्, अतः अनित्यतां नित्यं स्मर, तदर्थम् अहोरात्रं पुण्यं कर्तव्यम्। अतः अयमेव विषयः प्रकारान्तरेण भङ्ग्यन्तरेण भिन्नभिन्नप्रकारेण एवं ते एव विषयाः आगच्छन्ति। तदेव सौन्दर्यं श्लोकानां काव्यानां च। कुरु पुण्यम् अहोरात्रं
स्मर नित्यम् अनित्यताम्। संसर्गः इत्युक्ते सहवासः इत्यर्थः। एवं सर्वम् अशाश्वतम् इति सर्वदा स्मरतु, प्रतिक्षणं पुण्यकार्याणि करोतु इत्यर्थः। अद्य वयं 30 अत्यन्तं वेगेन गतवती, अतः पुनः पुनः तथैव कथने तदपेक्षा नूतनं किमपि इतोपि नवीनं विषयम् अग्रिम कोर्स् मध्ये कदाचित् पठेम। अत्र तु पर्याप्तं भवति, अतः 25-30 श्लोकाः एकस्यां कक्षायाम्। एवं किञ्चित् आपाततः एकवारं श्रवणं पठनं च कुर्वन्तः गच्छामः। इतोपि कक्षात्रये एतद् समाप्यते। अतः अद्य वस्तुतः न्यूनाः सन्ति, जनाः बहु न्यूनाः सन्ति। कदाचित् नवरात्रम् इति स्यात्, परन्तु श्वः अपि तु कक्षा अस्ति। आगामि सप्ताहे आवश्यकं चेत् तत्र नवमी अथवा अष्टमी किमपि भवति चेत् वयं विरामं स्वीकर्तुं शक्नुमः। अहं सूचयिष्यामि तद्। इदानीं कोऽपि प्रश्नः अस्ति चेत् भवानी अस्ति वा? भवानी एस् राव् अस्ति। महोदय नमस्ते। महोदय नमस्ते भगिनी। महोदय एग्जाम कदा भवति? कदा भवति इति अहं न जानामि, मया न पृष्टं। व्योम प्रायः अहं चिन्तयामि नवम्बर्, इतोपि बहु समयः अस्ति। डिसेम्बर् कदाचित् स्यात् वा, नवम्बर् अन्ते। आवश्यकं चेत् पृष्ट्वा वदामि ते कदा कुर्वन्ति इति। यतः अस्माभिः तु एतद् स्लाट्, अस्य कक्षायाः स्लाट् नवम्बर् 15 पर्यन्तम् इति चिन्तितम् आसीत्, किन्तु तावत् आवश्यकता न अभवत्। इदानीमेव एतत् समाप्यते, अतः एकमास सार्ध-एकमासः तु समयः अस्ति। अतः परीक्षाविषये बहु चिन्तां न कुर्वन्तु कृपया। अस्तु महोदय, हैप्पी नवरात्रि शुभाशय। धन्यवादः। यदि सर्वे इच्छन्ति कक्षां वयं स्किप् कर्तुं शक्नुमः। आगामि नवम एतद् वा पश्यामः। इन्दिराणी राव् अस्ति वा? Indrani Mahodaya, namaskaram. Namaste. I wanted to check, this is a part of the Vichakshana course also, Chittur board, Niti Chandrika, this is the same book, no? अहं विचक्षणा न जानामि भगिनी। मां तु एतत् नीतिचन्द्रिकां जानामि, अतः व्योमतः मम सूचना आसीत् एतत् पाठनीयम् इति। विचक्षणा इति अस्ति वा, अहं न जानामि तद्विषये। चित्तूर् बोर्ड् परीक्षा विषये एव अहं न जानामि, परन्तु एतत् किमपि तत्र सजेस्ट् कृतम् अस्ति, एकः सिलेबस् अस्ति इति, एतस्य पाठनं करणीयम् इति ज्ञातम्, अतः एतत् कृतम्। तद् भवती व्योम मध्ये एव विचारणीयम्, अथवा न जानामि वस्तुतः। And Bhagini, can you share a scanned copy of all the Subhashitas, one copy of the book? भवती संस्कृतेन किञ्चित् वदति वा भगिनी? इन्दिराणी भगिनी, भवती न वदति चेत् अहं फेल् अत्र। यदि छात्रः सम्यक् न वदति पाठितं, शिक्षकः अनुत्तीर्णः। इदानीं मां भवती पास् करोति वा फेल् करोति वा, वदतु। सत्यं न भवती क्लेशः भवति चेदपि चिन्ता नास्ति, कष्टेन संस्कृतेन वदतु। स्कैन्ड कॉपी इति वाक्य पदद्वयम् आङ्ग्लम्, अनन्तरं स्कैन्ड कॉपी शेर् कर्तुं शक्नोति वा इति। अस्तु, 50% संस्कृतेन उक्तवती भवती, अन्यत् 50% इंग्लिश्। क्षम्यतां नास्ति वा, तद् वेब्सैट् मध्ये नास्ति वा? अप्लोड् नास्ति वा? नास्ति। अस्तु, अहं वदामि। अहं न करोमि स्वयं, तद् ते व्योमजनाः कुर्वन्ति, अहं न करोमि, तत् सूचयामि। परन्तु भवत्या संस्कृतेन वक्तव्यं। कति वर्षेभ्यः पठन्ती अस्ति संस्कृतं? भवत्याः ऐडेण्टिफै, इदानीं किमपि ऐडी कार्ड् भवति, संस्कृतं जानाति इति वक्तुं संस्कृत सम्भाषणमेव प्रमाणं, तदेव सर्टिफिकेट्, प्रमाणपत्रं। मम कोविदा समाप्तं
हा कोविदा अभिज्ञा समाप्ता चेत् भवती चित्तूर् बोर्ड कोविदा एव वस्तुतः कोविदा इत्युक्ते पण्डिता इत्यर्थः महोदय महोदय विरामं मास्तु महोदय ब्रेक हा मास्तु ब्रेक् भवति मास्तु कंटिन्यूएशन वा अस्तु कंटिन्यूएशन आगामि सप्ताहे आगामि सप्ताहे वस्तुतः तदेव अहं पृष्टवती व्योम मध्ये अद्य श्वः आगामि सप्ताहे इत्युक्ते 10th 11th भवति तद् वस्तुतः अष्टमी सप्तमी अष्टमी एवं नवरात्रि भवति यदि अस्तु सर्वे आगच्छन्ति चेत् अहं करोमि मम कोऽपि क्लेशः नास्ति नैरन्तर्यं भवति पुनः ब्रेक् भवति चेत् ब्रेक भवति किल हा परन्तु पश्यतु अद्यैव 35-40 मेम्बर्स् सन्ति सर्वदा 65-70 भवति स्म अस्तु ये आगच्छन्ति अहं करोमि तत् अस्तु भगिनी इन्द्राणी भगिनी संस्कृतेन वदतु भवती कृपया अवश्यं धन्यवादः महोदय अस्तु तर्हि अन्य राजश्री अस्ति वा अहं चिन्तयामि विचक्षण परीक्षा मार्च मासे भविष्यति तद् तस्याः कदा सेप्टेम्बर् अभवत् न अभिज्ञा चित्तूरुतः एव भवन्तः इन्फार्मेशन् चित्तूर् परीक्षा अस्तु ततः एव इन्फार्मेशन् करेक्ट् इन्फार्मेशन् प्राप्नुवन्तु अहं न जानामि अस्तु भगिनि धन्यवादः अन्य कोऽपि अस्ति वा समापयामः वा श्वः पुनः मिलामः अन्य कोऽपि नास्ति भगिनि अन्य कोऽपि नास्ति महोदय अस्तु तर्हि अहं समापयामः धन्यवादः सर्वेभ्यः धन्यवादः धन्यवादः महोदय